मनुष्यान्तमन्तं मनुष्यश्रियै श्रियै मनुष्यान्तमन्तं मनुष्यश्रियै मनुष्यश्रियै श्रियै मनुष्यश्रियै गत्वा गत्वा श्रियै मनुष्यश्रियै गत्वा श्रियै गत्वा गत्वा श्रियै श्रियै गत्वानि गत्वा श्रियै श्रियै गत्वानि गत्वा गत्वा निवर्तते वर्तते निगत्वा गत्वा निवर्तते निवर्तते वर्तते निवर्तते तादन्तात् वर्तते निवर्तते तादन्तात् वर्तते वर्तते देवैवान्ताद्वर्तते वर्ततेऽन्ता देवैवान्तादन्ता देवान्तमन्तमेवान्तादन्ता देवान्तम् एवान्तमन्तमेवैवान्तमान्तमेवैवान्तमान्तमन्तमारभते रभतान्तमन्तमारभते रभते न रभत आरभते न रभते रभते न ततस्ततो न रभते रभते न ततः पापीयान् ततो न ततः पापीयान् पापीयान् ततस्ततः पापीयान् भवति भवति पापीयान् ततस्ततः पापीयान् भवति भवति पापीयान् भवति मञ्चग्रान् भवति पापीयान् भवति मञ्चग्रान् भवति भवति मञ्चग्रान् गृह्णेत मञ्चग्रान् भवति मञ्चग्रान् गृह्णेत मञ्चग्रान् गृह्णेता विचरन् गृह्णेत मञ्चग्रान् गृह्णेता विचरन् विचरन् गृह्णेता विचरन्नात्तपात्रम विचरन् गृह्णेता विचरन्नात्तपात्रं विचरन्नात्तपात्रं वैवात्तपात्रं विचरन्नात्तपात्रं वै नित्यभिचरन्नात्तपात्रं वैवात्तपात्रमात्तपात्रं वा एतदेतद्वात्तपात्रमात्तपात्रं वा एतत्पात्रमित्यात्तपात्रं वा एतदेतद्वैवा एतद्यद्यदेतद्वैवा एतद्यदेतद्यन्मन्थिपात्रं यदेतदेतद्यन्मन्थिपात्रं मन्थिपात्रं यद्यन्मन्थिपात्रं मृत्युना मन्थिपात्रं यद्यन्मन्थिपात्रं मृत्युना मन्थिपात्रं मृत्युनैवैव मृत्युना मन्थिपात्रं मृत्युनैव मन्थिपात्रमिति मन्थिपात्रं मृत्युनैवैव मृत्युनैवैनमेव मृत्युना मृत्युनैवैनं ग्राहयति ग्राहयत्येनमेवैनं ग्राहयति ग्राहयत्येनमेनं ग्राहयति ग्राहयत्येनमेनं ग्राहयति ग्राहयति ताजकार्तिमार्तिं ताजग्राहयति ताजकार्तिं क्रीणाग्रान् गृह्णेत क्रीणाग्रान् गृह्णेत यस्य गृह्णेता क्रीणाग्रान् गृह्णेत यस्य गृह्णेत यस्य पिता यस्य गृह्णेत यस्य पिता यस्य पितामहः पुण्यः पितामहः पितामहः पुण्यः पितामहः पुण्यः स्यात् पुण्यः पितामहः पुण्यः स्यात् पुण्यः स्यात् तथा स्यात् पुण्यः स्यात् तथा स्यात् तन्न प्राप्नुयान्न तत्तन्न प्राप्नुयात् वाचा प्राप्नुयान्न प्राप्नुयात् वाचा प्राप्नुयात् वाचा वै वाचा प्राप्नुयात् वाचा वै वाचा वा एष वै वाचा वा एषः एष वै वा एष इन्द्रियेणैष वै वा
एष इन्द्रियेण एष इन्द्रियेण विलीन्द्रियेणैष एष इन्द्रियेण विलीन्द्रियेणेन्द्रियेण व्यर्थते विन्द्रियेणेन्द्रियेण व्यर्थते विव्यर्थते यस्यर्थते विव्यर्थते यस्यर्थते यस्य पिता पिता यस्यर्थते यस्य पिता यस्य पिता पितामहः पितामहः पिता यस्य पिता पितामहः पितामहः पिता पिता पितामहः पुण्यः पुण्यः पितामहः पिता पिता पितामहः पुण्यः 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 पितामहः पितामहः पुण्यो भवति भवति पुण्यः पितामहः पितामहः पुण्यो भवति पुण्यः पुण्यो भवत्यथाथ भवति पुण्यः पुण्यो भवत्यथाथ भवति भवत्यथ तत्तदथ भवति भवत्यथ तदथाथ तन्न तदथाथ तन्न तन्न प्राप्नोति प्राप्नोति तन्न प्राप्नोति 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 न प्राप्नोत्युरः प्राप्नोति न प्राप्नोत्युरः प्राप्नोति प्राप्नोत्युरैवेवोरः प्राप्नोति प्राप्नोत्युरैव प्राप्नोति प्राप्नोति उरैवैतदेतदिवोरैवैतदेतदिवे वैतद्यज्ञस्य यज्ञस्यैतदिवे वैतद्यज्ञस्य यज्ञस्यैतदेतद्यज्ञस्य वाग्वाग्यज्ञस्यैतदेतद्यज्ञस्य वाग्यज्ञस्य यज्ञस्य वागिवेव वाग्यज्ञस्य यज्ञस्य वागिवेव वाग्वागिभयत्यदिव वाग्वागिभयत् कृणो यदि वे वयदा कृणः कृणो यद्यदा कृणो वाचा वाचा कृणो यद्यदा कृणो वाचा वाचा कृणः कृणो वाचैवैव वाचा कृणः कृणो वाचैवैव वाचा वाचैवैनमेनमेव वाचा वाचैवैनम् इन्द्रियेणेन्द्रियेणैनमेवैवैनमिन्द्रियेणेन्द्रियेणैनमेनमिन्द्रियेण सगोसमिन्द्रियेणैनमेनमिन्द्रियेण समिन्द्रियेणेन्द्रियेण समर्थयत्यर्थयति समिन्द्रियेणेन्द्रियेण समर्थयति समर्थयत्यर्थयति सकं समर्थयति नार्थयति सकं समर्थयति नार्थयत्यर्थयति न ततस्ततो नार्थयत्यर्थयति न ततः पापीयान् पापीयान् ततो न ततः पापीयान् ततस्ततः पापीयान् भवति भवति पापीयान् ततस्ततः पापीयान् भवति पापीयान् भवति भवति पापीयान् पापीयान् भवत्युक्षाग्रान् भवति पापीयान् पापीयान् भवत्युक्षाग्रान् भवति भवत्युक्षाग्रान् गृह्णीत गृह्णीतोक्षाग्रान् भवति भवत्युक्षाग्रान् गृह्णीत क्षाग्रान् गृह्णीत गृह्णीतोक्षाग्रान् गृह्णीताभिचर्यमाणो गृह्णीतोक्षाग्रान् गृह्णीताभिचर्यमाणो गृह्णीताभिचर्यमाणः सर्वेषां सर्वेषामभिचर्यमाणो गृह्णीताभिचर्यमाणः सर्वेषामभिचर्यमाणः सर्वेषां वै वै सर्वेषामभिचर्यमाणोऽभिचर्यमाणः सर्वेषां वै विचर्यमाण इत्यभिचर्यमाणः सर्वेषां वै वै सर्वेषां वा एतदेतद्वै सर्वेषां वा एतदेतद्वै वा एतत्पात्राणामेतद्वै वा एतत्पात्राणामेतदेतत्पात्राणामिन्द्रियमिन्द्रियं पात्राणामेतदेतत्पात्राणामिन्द्रियं पात्राणामिन्द्रियं यद्यदिन्द्रियं पात्राणामिन्द्रियं यद्यदिन्द्रियमिन्द्रियं यदुक्षपात्रमुक्षपात्रं यदिन्द्रियमिन्द्रियं यदुक्षपात्रं यद्यदुक्षपात्रं सर्वेण सर्वेणोक्षपात्रं यद्यदुक्षपात्रं सर्वेणोक्षपात्रमुक्षपात्रं सर्वेणैवैव सर्वेणोक्षपात्रमुक्षपात्रं सर्वेणैव पात्रमित्युक्षापात्रं सर्वेणैवैव सर्वेणैवैनमेनमेव प्रयुङ्के
प्रप्रयुङ्क्ते सरस्वती सरस्वती युङ्क्ते प्रप्रयुङ्क्ते सरस्वती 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 युङ्क्ते युङ्क्ते सरस्वत्यभ्यभि सरस्वती युङ्क्ते युङ्क्ते सरस्वत्यभि सरस्वत्यभ्यभि सरस्वती सरस्वत्यभिनो नो अभिसरस्वती सरस्वत्यभिनः अभिनो नो अभ्यभिनो नेषि नेषिनो अभ्यभिनो नेषि नो नेषि नेषिनो नो नेषि वस्यो वस्यो नेषिनो नो नेषि वस्यः वस्यो वस्यो नेषि नेषि वस्य इति वस्यो नेषि नेषि वस्य इति वस्य इति पुरोरुचमिति वस्य इति पुरोरुचम् पुरोरुचमिति पुरोरुचं कुर्यात् कुर्यात् पुरोरुचमिति पुरोरुचं कुर्यात् पुरोरुचं कुर्यात् वाक् वाक् कुर्यात् पुरोरुचं कुर्यात् पुरोरुचमिति पुरहारुचम् कुर्यात् वाक् वाक् कुर्यात् वाक् वै वै वाक् कुर्यात् वाक् वै वै वाक् वाक् वै सरस्वती सरस्वती वै वाक् वाक् वै सरस्वती सरस्वती वै वै सरस्वती वाचा वाचा सरस्वती वै वै सरस्वती वाचा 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 सरस्वती सरस्वती वाचैवैव वाचा सरस्वती सरस्वती वाचैव वाचैवैव वाचा वाचैवैनमेनमेव वाचा वाचैवैनम् नमत्यत्येन मे नमति प्रात्येन मे नमति प्रात्यति प्रयुङ्क्ते युङ्क्ते प्रात्यति प्रयुङ्क्ते प्रप्रयुङ्क्ते मायुङ्क्ते प्रप्रयुङ्क्ते मायुङ्क्ते युङ्क्ते मा त्वत्वन्मायुङ्क्ते युङ्क्ते मा त्वत्तन्मा त्वक्षेत्राणि क्षेत्राणि त्वन्मा त्वक्षेत्राणि क्षेत्राणि क्षेत्राणि त्वत्वक्षेत्राण्यरणान्यरणानि क्षेत्राणि त्वत्वक्षेत्राण्यरणानि क्षेत्राण्यरणान्यरणानि क्षेत्राणि क्षेत्राण्यरणानि गन्मगन्मारणानि क्षेत्राणि क्षेत्राण्यरणानि गन्मारणान्यरणानि गन्मेतीति गन्मारणान्यरणानि गन्मेतीति गन्मगन्मेत्याह हेति गन्मगन्मेत्याह हेदीत्याह मृत्योर्मृत्योराहेदीत्याह मृत्योराः मृत्योर्वै वै मृत्योराः मृत्योर्वै वै मृत्योर्वै क्षेत्राणि क्षेत्राणि वै मृत्योर्वै क्षेत्राणि क्षेत्राणि वै वै क्षेत्राण्यरणान्यरणानि क्षेत्राणि वै वै क्षेत्राण्यरणानि क्षेत्राणि क्षेत्राण्यरणानि तेन तेनारणानि क्षेत्राणि क्षेत्राण्यरणानि तेन तेनारणान्यरणानि तेनैवैव तेनारणान्यरणानि तेनैव तेनैव मृत्योरेव तेन तेनैव मृत्योरेवैव मृत्योः क्षेत्राणि क्षेत्राणि मृत्योरेवैव मृत्योः क्षेत्राणि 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 न क्षेत्राणि क्षेत्राणि न गच्छति न क्षेत्राणि न गच्छति न गच्छति पूर्णान् गच्छति न गच्छति पूर्णान् गच्छति पूर्णान् ग्रहान् पूर्णान् गच्छति पूर्णान् ग्रहान् पूर्णान् ग्रहान् गृह्णीयात् ग्रहान् पूर्णान् ग्रहान् गृह्णीयात् ग्रहान् गृह्णीयादामयाविनो गृह्णीयात् ग्रहान् गृह्णीयादामयाविनः गृह्णीयादामयाविनः प्राणानामयाविनो गृह्णीयादामयाविनः प्राणानामयाविनः प्राणान् वै वै प्राणानामयाविनः प्राणान् वै प्राणान् वा एतस्यैतस्य वै प्राणान् वा एतस्य एतस्यैतस्य वै वा एतस्य शुक्षुगेतस्य वै वा एतस्य शुगेतस्यैतस्य शुगृच्छत्युच्छति शुगेतस्यैतस्य शुगृच्छति शुक्षुगृच्छति यस्य यस्यच्छति शुक्षुगृच्छति यस्यच्छत्युच्छति यस्यामयत्यामयति यस्यच्छत्युच्छति यस्यामयति यस्यामयति प्राणा आमयति यस्यामयति प्राणा आमयत्यामयति प्राणाग्रहाः प्राणा आमयत्यामयति प्राणाग्रहाः प्राणान् ग्रहाः प्राणान् इति प्राणान् ग्रहाः प्राणानेवैव प्राणान् ग्रहाः प्राणानेव प्राणानेव
देवास्यास्यैव प्राणान् प्राणानिति देवास्यास्यैवैवास्य शुचः शुचोऽस्यैवैवास्य शुचः शुचोऽस्यास्य शुचो मुञ्चति शुचोऽस्यास्य शुचो मुञ्चति शुचः शुचो मुञ्चत्युतोतमुञ्चति शुचः शुचो मुञ्चत्युत यदि यद्युत मुञ्चत्युत यदि यदि यदीतासुर्भवति यदीतासुर्भवति भवति जीवति भवतीतासुर्भवति जीवति भवति जीवत्येवैव जीवति भवति जीवत्येव पूर्णानेव जीवत्येव पूर्णानेवैव पूर्णान् ग्रहान् पूर्णानेवैव पूर्णान् ग्रहान् गृह्णीयात् ग्रहान् पूर्णान् ग्रहान् गृह्णीयात् ग्रहान् गृह्णीयात् गृह्णीयात् ग्रहान् गृह्णीयात् पर्जन्यः पर्जन्यो यरिः गृह्णीयात् पर्जन्यः पर्जन्यो यरिः पर्जन्यो नन पर्जन्यो यरिः पर्जन्यो न पर्जन्यः पर्जन्यो न वर्षेन्न पर्जन्यः पर्जन्यो न वर्षेन्न वर्षेत् प्राणान् वर्षेन् वर्षेत् प्राणान् वर्षेत् प्राणान् वै प्राणान् वर्षेत् प्राणान् वै प्राणान् वा एतर्हि वै प्राणान् वा एतर्हि प्राणानिति एतर्हि वै वा एतर्हि प्रजानामेतर्हि वै वा एतर्हि प्रजानामेतर्ह्येतर्हि प्रजानागुंशुक्ष प्रजानामेतर्ह्येतर्हि प्रजानागुंशुक्ष प्रजानागुंशुक्षत्युच्छति प्रजानागुंशुक्षति प्रजानामिति शुक्षत्युच्छति शुक्षुगच्छति यरिः यत्युच्छति शुक्षुगच्छति यरिः यत्युच्छत्युच्छति यरिः पर्जन्यः पर्जन्यो यत्युच्छत्युच्छति यरिः पर्जन्यः पर्जन्यो यरिः पर्जन्यो नन पर्जन्यो यरिः पर्जन्यो न पर्जन्यः पर्जन्यो न वर्षति न पर्जन्यः पर्जन्यो न वर्षति न वर्षति प्राणा वर्षति न वर्षति प्राणा वर्षति प्राणाग्रहा प्राणा वर्षति प्राणानेवैव प्राणानेव प्रजानामेव प्राणानेव प्राणानिति प्रजानामेवैव प्रजानागुंशुचः प्रजानामेवैव प्रजानागुंशुचः शुचः प्रजानागुंशुचो मुञ्चति शुचः प्रजानागुंशुचो मुञ्चति प्रजानामिति मुञ्चति शुचः शुचो मुञ्चति ताजक्ताजङ्मुञ्चति शुचः शुचो मुञ्चति मुञ्चति ताजक्प्रदाजङ्मुञ्चति प्रवर्षति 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 यत्रो वै गायत्रो वा ऐन्द्रवायव वै गायत्रो वा ऐन्द्रवायवः इंद्रवाजपो वै वा इंद्रवाजपो गायत्रं गायत्रमैन्द्रवाजपो वै वा इंद्रवाजपो गायत्रम् इंद्रवाजपो गायत्रमैन्द्रवाजव ऐन्द्रवाजपो गायत्रं प्रायणीयं गायत्रमयि इंद्रवाजपो गायत्रं प्रायणीयम् इंद्रवाजवैन्द्रवाजवः
प्रायणीयं प्रायणीयं गायत्रं गायत्रं प्रायणीयमहरः प्रायणीयं गायत्रं गायत्रं प्रायणीयमहरः प्रायणीयं प्रायणीयमहस्तस्मात् तस्मादः प्रायणीयं प्रायणीयमहस्तस्मात् प्रायणीयमिति प्रायणीयं हस्तस्मात् तस्मादहरहस्तस्मात् प्रायणीये प्रायणीये तस्मादहरहस्तस्मात् प्रायणीये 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 तस्मात् तस्मात् प्रायणीये हन्नहं प्रायणीये तस्मात् तस्मात् प्रायणीये हन्ने प्रायणीये हन्नहं प्रायणीये प्रायणीये हन्न इन्द्रवाजवो हन् प्रायणीये प्रायणीये हन्न इन्द्रवाजवः इति प्रायणीये इन्द्रवाजवो हन्न हन्न इन्द्रवाजवो गृह्यते गृह्यत इन्द्रवाजवो हन्न हन्न इन्द्रवाजवो गृह्यते इन्द्रवाजवो गृह्यते गृह्यत इन्द्रवाजव इन्द्रवाजवो गृह्यते स्वे स्वे गृह्यत इन्द्रवाजव इन्द्रवाजव गृह्यते स्वे इन्द्रवाजवः स्वे स्वे गृह्यते गृह्यते स्व एवैव स्वे गृह्यते गृह्यते स्व एव स्वे स्व एवैनमेनमेव स्वे स्व एवैनम् एवैनमेनमेवैवैनमायतन आयतन एनमेवैवैनमायतने आयतने गृह्णाति गृह्णात्यायतन एनमेनमायतने गृह्णाति आयतने गृह्णाति गृह्णात्यायतन आयतने गृह्णाति त्रैष्टुभस्त्रैष्टुभो गृह्णात्यायतन आयतने गृह्णाति त्रैष्टुभः त्रैष्टुभस्त्रैष्टुभो गृह्णाति गृह्णाति त्रैष्टुभो वै वै त्रैष्टुभो गृह्णाति गृह्णाति त्रैष्टुभो वै वै त्रैष्टुभस्त्रैष्टुभो वै शुक्रः शुक्रो वै त्रैष्टुभस्त्रैष्टुभो वै शुक्रः शुक्रो वै वै शुक्रस्त्रैष्टुभं त्रैष्टुभगं शुक्रो वै वै शुक्रस्त्रैष्टुभं त्रैष्टुभगो शुक्रः शुक्रस्त्रैष्टुभं द्वितीयं द्वितीयं त्रैष्टुभगो शुक्रः शुक्रस्त्रैष्टुभं द्वितीयं त्रैष्टुभं द्वितीयं द्वितीयं त्रैष्टुभं त्रैष्टुभं द्वितीयमहरः द्वितीयं त्रैष्टुभं त्रैष्टुभं द्वितीयमः द्वितीयं द्वितीयमहस्तस्मात् तस्मादः द्वितीयं द्वितीयमहस्तस्मात् तस्मादहस्तस्मात् द्वितीये द्वितीये तस्मादहस्तस्मात् द्वितीये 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 तस्मात् तस्मात् द्वितीये हन्नहं द्वितीये तस्मात् तस्मात् द्वितीये हन्नो द्वितीये हन्नहं द्वितीये द्वितीये हन् शुक्रः शुक्रो हन् द्वितीये द्वितीये हन् शुक्रः शुक्रो हन्नहं शुक्रो गृह्यते गृह्यते शुक्रो हन्नहं शुक्रो गृह्यते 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 शुक्रः शुक्रो गृह्यते स्वे स्वे गृह्यते शुक्रः शुक्रो गृह्यते स्वे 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 गृह्यते गृह्यते स्व एवैव स्वे गृह्यते गृह्यते स्व एवैव स्वे स्व एवैनमेनमेव स्वे स्व एवैनम् एवैनमेवैवैनमागतने आयतन एनमेनमायतने गृह्णाति गृह्णात्यायतन एनमेनमायतने गृह्णाति आयतने गृह्णाति गृह्णात्यायतन आयतने गृह्णाति जागतो जागतो गृह्णात् आयतन आयतने गृह्णाति जागतः आयतन इत्यायतने जागतो जागतो गृह्णाति गृह्णाति जागतो वै वै जागतो गृह्णाति गृह्णाति जागतो वै जागतो जागतो वा आग्रेण आग्रेणो वै जागतो जागतो वा आग्रेणः आग्रेणो वै वा आग्रेणो जागतं जागतमाग्रेणो वै वा आग्रेणो जागतम् आग्रेणो जागतं जागतमाग्रेण आग्रेणो जागतं तृतीयं तृतीयं जागतमाग्रेण आग्रेणो जागतं तृतीयं जागतं तृतीयं तृतीयं जागतं जागतं तृतीयमहरहस्तृतीयं जागतं जागतं तृतीयमहरहस्तृतीयं तृतीयमहस्तस्मात् तस्मादहस्तृतीयं तृतीयमहस्तस्मात् तस्मादहरहस्तस्मात् तृतीये तृतीये तस्मादहरहस्तस्मात् तृतीये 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 तस्मात् तस्मात् तृतीये हन्नहं तृतीये तस्मात् तस्मात् तृतीये हन्नो तृतीये हन्नहं तृतीये तृतीये हन्नाग्रेणो हन् तृतीये तृतीये हन्नाग्रेणः आग्रेणो हन्नहन्नाग्रेणो गृह्यते गृह्यत आग्रेणो हन्नहन्नाग्रेणो गृह्यते गृह्यते गृह्यत आग्रेणो गृह्यते स्वे स्वे गृह्यत आग्रेणो
गृह्यते स्वे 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 गृह्यते गृह्यते स्व एवैव स्वे गृह्यते गृह्यते स्व एव स्वे स्व एवैनमेनमेव स्वे स्व एवैनम् एवैनमेनमेवैवैनमायतन आयतन एनमेवैवैनमायतने आयतन आयतनेनमेनमायतने गृह्णाति गृह्णात्यायतन एनमेनमायतने गृह्णाति आयतने गृह्णाति गृह्णात्यायतन आयतने गृह्णात्येतदेतद् गृह्णात्यायतन आयतने गृह्णात्येतद् आयतन इत्यायतने गृह्णात्येतदेतद् गृह्णाति गृह्णात्येतद्वै वा एतद् गृह्णाति गृह्णात्येतद्वै एतद्वैवा एतदेतद्वै यज्ञं यज्ञं वा एतदेतद्वै यज्ञं वै यज्ञं यज्ञं वै वै यज्ञमापदावद्यज्ञं वै वै यज्ञमापद यज्ञमापदावद्यज्ञं यज्ञमापद्यत्यदापद्यज्ञं यज्ञमापद्यत् यद्यदापदापद्यच्छन्दागुंसि छन्दागुंसि यदापदापद्यच्छन्दागुंसि छन्दागुंसि छन्दागुंसि यद्यच्छन्दागस्याप्नोत्याप्नोति छन्दागुंसि यद्यच्छन्दागस्याप्नोति छन्दागस्याप्नोत्याप्नोति छन्दागुंसि छन्दागस्याप्नोति यद्यदाप्नोति छन्दागुंसि छन्दागस्याप्नोति यत् आप्नोति यद्यदाप्नोत्याप्नोति यदाग्रयणः आग्रयणो यदाप्नोत्याप्नोति यदाग्रयणः आग्रयणो यद्यदाग्रयणश्वश्व आग्रयणो यद्यदाग्रयणश्व आग्रयणाग्रयणश्व गृह्यते गृह्यते श्वाग्रयणाग्रयणश्व गृह्यते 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 श्वश्व गृह्यते यत्र यत्र गृह्यते श्वश्व गृह्यते यत्र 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 गृह्यते गृह्यते यत्रैवैव यत्र गृह्यते गृह्यते यत्रैव यत्र यत्रैव यज्ञं यज्ञमेव यत्र यत्रैव यज्ञम् एव यज्ञं यज्ञमेवैव यज्ञमदृशन्नदृशं यज्ञमेवैव यज्ञमदृशम् यज्ञमदृशन्नदृशं यज्ञं यज्ञमदृशं ततस्ततो दृशं यज्ञं यज्ञमदृशं ततः ततस्ततो दृशन्नदृशं तत एवैव ततो दृशन्नदृशं तत एवैव ततस्तत एवैनमेनमेव ततस्तत एवैनम् एवैनमेनमेवैवैनं पुनः पुनरेनमेवैवैनं पुनः पुनः पुनरेनमेनं पुनः पुनरेनमेनं पुनः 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 प्रयुङ्क्ते युङ्क्ते पुनः पुनः प्रयुङ्क्ते युङ्क्ते प्रप्रयुङ्क्ते जगन्मुखो जगन्मुखो युङ्क्ते प्रप्रयुङ्क्ते जगन्मुखः जगन्मुखो जगन्मुखो युङ्क्ते युङ्क्ते जगन्मुखो वै वै जगन्मुखो युङ्क्ते युङ्क्ते जगन्मुखो वै जगन्मुखो वै वै जगन्मुखो जगन्मुखो वै द्वितीयो द्वितीयो वै जगन्मुखो जगन्मुखो वै द्वितीयः जगन्मुख इति जगन्मुखः वै द्वितीयो द्वितीयो वै वै द्वितीयस्त्रिरात्रस्त्रिरात्रो द्वितीयो वै वै द्वितीयस्त्रिरात्रः स्त्रिरात्रो द्वितीयो द्वितीयस्त्रिरात्रो जागतो जागतस्त्रिरात्रो द्वितीयो द्वितीयस्त्रिरात्रो जागतः रात्रो जागतो जागतस्त्रिरात्रस्त्रिरात्रो जागत आग्रेण आग्रेणो जागतस्त्रिरात्रस्त्रिरात्रो जागत आग्रेणः आग्रेण आग्रेणो जागतो जागत आग्रेणो यद्यदा आग्रेणो जागतो जागत आग्रेणो यद् यद्यदाग्रेणाग्रेणो यच्चतुर्थे चतुर्थे यदाग्रेणाग्रेणो यच्चतुर्थे चतुर्थे यद्यच्चतुर्थे हन्नः ग्रश्चतुर्थे यद्यच्चतुर्थे चतुर्थे हन्नः ग्रश्चतुर्थे चतुर्थे हन्नाग्रेणो ग्रश्चतुर्थे चतुर्थे हन्नाग्रेणः हन्नाग्रेण आग्रेणो हन्नाग्रेणो गृह्यते गृह्यताग्रेणो हन्नाग्रेणो गृह्यते गृह्यते गृह्यताग्रेणाग्रेणो गृह्यते स्वे स्वे गृह्यताग्रेणाग्रेणो गृह्यते स्वे गृह्यते स्वे स्वे गृह्यते गृह्यते स्व एवैव स्वे गृह्यते गृह्यते स्व एव स्वे स्व एवैनमेनमेव स्वे स्व एवैनम् एवैनमेनमेवैवैनमायतन आयतन एनमेवैवैनमायतने एनमायतने गृह्णाति गृह्णात्यायतन एनमेनमायतने गृह्णाति आयतने गृह्णाति गृह्णात्यायतन आयतने गृह्णात्यथो अथो गृह्णात्यायतन आयतने गृह्णात्यथो आयतन इत्यायतने अथो गृह्णाति गृह्णात्यथो स्वभ्यस्वमथो गृह्णाति गृह्णात्यथो स्वम् अथो स्वभ्यस्वमथो अथो स्वमेवैव स्वमथो अथो स्वमेव स्वमेवैव
स्वर्गस्वमेव छन्दश्छन्द एव स्वर्गस्वमेव छन्दः छन्दश्छन्द एवैव छन्दोन्वनुछन्द एवैव छन्दोनु छन्दोन्वनुछन्दश्छन्दो न पर्यावर्तन्ते पर्यावर्तन्ते न छन्दश्छन्दो न पर्यावर्तन्ते पर्यावर्तन्तेन्वनु पर्यावर्तन्ते राथन्तरो राथन्तरः पर्यावर्तन्तेन्वनु पर्यावर्तन्ते राथन्तरः पर्यावर्तन्ते राथन्तरो राथन्तरः पर्यावर्तन्ते पर्यावर्तन्ते राथन्तरो वै वै राथन्तरः पर्यावर्तन्ते पर्यावर्तन्ते राथन्तरो वै पर्यावर्तन्त इति पर्यावर्तन्ते राथन्तरो वै वै राथन्तरो राथन्तरो वा ऐन्द्रवाजवो वै राथन्तरो राथन्तरो वा ऐन्द्रवाजवः राथन्तर इति राथम् ऐन्द्रवाजवो वै वा ऐन्द्रवाजवो राथन्तरगो राथन्तरमैन्द्रवाजवो वै वा ऐन्द्रवाजवो राथन्तरम् ऐन्द्रवाजवो राथन्तरगो राथन्तरमैन्द्रवाजव ऐन्द्रवाजवो राथन्तरं पञ्चमं पञ्चमगो राथन्तरमैन्द्रवाजव ऐन्द्रवाजवो राथन्तरं पञ्चमम् ऐन्द्रवाजवैन्द्रवाजवः राथन्तरं पञ्चमं पञ्चमगो राथन्तरं पञ्चमः हरः पञ्चमगो राथन्तरं पञ्चमः राथन्तरमिति राथम् पञ्चमः हरः पञ्चमं पञ्चमः हस्तस्मात् तस्मादः पञ्चमं पञ्चमः हस्तस्मात् तस्मादहरहस्तस्मात् पञ्चमे पञ्चमे तस्मादहरहस्तस्मात् पञ्चमे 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 तस्मात् पञ्चमे हन्नहन् पञ्चमे तस्मात् पञ्चमे हन् पञ्चमे हन्नहन् पञ्चमे पञ्चमे हन्नैन्द्रवाजव ऐन्द्रवाजवो हन् पञ्चमे पञ्चमे हन्नैन्द्रवाजवः ऐन्द्रवायव ऐन्द्रवायवो हन्नहन्नैन्द्रवायवो गृह्यते गृह्यत ऐन्द्रवायवो हन्नहन्नैन्द्रवायवो गृह्यते ऐन्द्रवाजवो गृह्यते गृह्यत ऐन्द्रवाजव ऐन्द्रवाजवो गृह्यते स्वे स्वे गृह्यत ऐन्द्रवाजव ऐन्द्रवाजवो गृह्यते स्वे ऐन्द्रवायव इत्यैन्द्रवायवः स्वे स्वे गृह्यते गृह्यते स्व एवैव स्वे गृह्यते गृह्यते स्व एव एवैव स्वे स्व एवैनमेनमेव स्वे स्व एवैनम् एवैनमेवैवैनमायतन आयतन एनमेनमायतने गृह्णाति गृह्णात्यायतन एनमेनमायतने गृह्णाति आयतने गृह्णाति गृह्णात्यायतन आयतने गृह्णाति भारहतो भारहतो गृह्णात्यायतन आयतने गृह्णाति भारहतः आयतन इत्यायतने भारहतो भारहतो गृह्णाति गृह्णाति भारहतो वै वै भारहतो गृह्णाति गृह्णाति भारहतो वै बारहतो वै शुक्रः शुक्रो वै बारहतो वै शुक्रः शुक्रो वै वै शुक्रो बारहतं बारहतगं शुक्रो वै वै शुक्रो बारहतं शुक्रो बारहतगं शुक्रः शुक्रो बारहतगं षष्ठगं षष्ठं बारहतगं शुक्रः शुक्रो बारहतगं षष्ठं बारहतगं षष्ठं बारहतं बारहतगं षष्ठमहरः षष्ठं बारहतं बारहतगं षष्ठमः षष्ठमहरः षष्ठगं षष्ठमहस्तस्मात् तस्मादः षष्ठगं षष्ठमहस्तस्मात् तस्मादहरहस्तस्मात् षष्ठे षष्ठे तस्मादहरहस्तस्मात् षष्ठे षष्ठे तस्मात् षष्ठे हन्नहन् षष्ठे तस्मात् षष्ठे हन् षष्ठे हन्नहन् षष्ठे षष्ठे हन् शुक्रः शुक्राहं षष्ठे षष्ठे हन् शुक्राहं शुक्रः शुक्रो हन्नहन् शुक्रो गृह्यते गृह्यते शुक्रो हन्नहन् शुक्रो गृह्यते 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 शुक्रः शुक्रो गृह्यते स्वे स्वे गृह्यते शुक्रः शुक्रो गृह्यते स्वे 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 गृह्यते गृह्यते स्व एवैव स्वे गृह्यते गृह्यते स्व एव स्वे स्व एवैनमेनमेव स्वे स्व एवैनम् एवैनमेनमेवैवैनमायतन आयतन एनमेवैवैनमायतने आयतन आयतन एनमेनमायतने गृह्णाति गृह्णात्यायतन एनमेनमायतने गृह्णाति आयतने गृह्णाति गृह्णात्यायतन आयतने गृह्णात्येतदेतद् गृह्णात्यायतन आयतने गृह्णात्येतद् आयतन इत्यायतने
एतदेतद्गृह्णाति गृह्णात्येतद्वै वा एतद्गृह्णाति गृह्णात्येतद्वै वा एतदेतद्वै द्वितीयं द्वितीयं वा एतदेतद्वै द्वितीयं वै द्वितीयं द्वितीयं वै वै द्वितीयं यज्ञं यज्ञं द्वितीयं वै वै द्वितीयं यज्ञं द्वितीयं यज्ञं यज्ञं द्वितीयं द्वितीयं यज्ञमापदापद्यज्ञं द्वितीयं द्वितीयं यज्ञमापद यज्ञमापदापद्यज्ञं यज्ञमापद्यत्यदापद्यज्ञं यज्ञमापद्यत् छन्दागुंसि छन्दागुंसि गदापदापद्यच्छन्दागुंसि छन्दागुंसि छन्दागुंसि यद्यच्छन्दागस्याप्नोत्याप्नोति छन्दागुंसि यद्यच्छन्दागस्याप्नोति छन्दागस्याप्नोत्याप्नोति छन्दागुंसि छन्दागस्याप्नोति यद्यदाप्नोति छन्दागुंसि छन्दागस्याप्नोति यत् आप्नोति यद्यदाप्नोत्याप्नोति यच्छुक्रः शुक्रो यदाप्नोत्याप्नोति यच्छुक्रः शुक्रो यद्यच्छुक्रश्व शुक्रो यद्यच्छुक्रश्व शुक्रश्व गृह्यते गृह्यते शुक्रः शुक्रश्व गृह्यते गृह्यते श्वश्व गृह्यते यत्र यत्र गृह्यते श्वश्व गृह्यते यत्र यत्र गृह्यते गृह्यते यत्रैवैव यत्र गृह्यते गृह्यते यत्रैव यत्र यत्रैव यज्ञं यज्ञमेव यत्र यत्रैव यज्ञं यज्ञमेवैव यज्ञमदृशन् नदृशन् यज्ञमेवैव यज्ञमदृशन् यज्ञमदृशन् यज्ञं यज्ञमदृशन् ततस्ततो दृशन् यज्ञं यज्ञमदृशन् ततः ततस्ततो दृशन् नदृशन् तत एवैव ततो दृशन् नदृशन् तत एव एवैव ततस्तत एवैनमेनमेव ततस्तत एवैनम् एवैनमेनमेवैवैनं पुनः पुनरेनमेवैवैनं पुनः पुनरेनमेनं पुनः पुनरेनमेनं पुनः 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 प्रयुङ्क्ते युङ्क्ते प्रपुनः पुनः प्रयुङ्क्ते प्रयुङ्क्ते तिष्ठन्मुखस्तिष्ठन्मुखो युङ्क्ते प्रयुङ्क्ते तिष्ठन्मुखः तिष्ठन्मुखो युङ्क्ते युङ्क्ते तिष्ठन्मुखो वै वै तिष्ठन्मुखो युङ्क्ते युङ्क्ते तिष्ठन्मुखो वै वै तिष्ठन्मुखस्तिष्ठन्मुखो वै तृतीयस्तृतीयो वै तिष्ठन्मुखस्तिष्ठन्मुखो वै तृतीयः तिष्ठन्मुख इति त्रिष्टुमुखः तृतीयो वै वै तृतीयस्त्रिरात्रस्त्रिरात्रस्तृतीयो वै वै तृतीयस्त्रिरात्रः तृतीयस्त्रिरात्रस्त्रिरात्रस्त्रैष्टुभस्त्रैष्टुभस्त्रिरात्रस्त्रैष्टुभः रात्रस्त्रैष्टुभस्त्रिरात्रस्त्रिरात्रस्त्रैष्टुभः शुक्रः शुक्रः रात्र इति शुक्रस्त्रैष्टुभस्त्रैष्टुभः शुक्रो यद्यच्छुक्रस्त्रैष्टुभस्त्रैष्टुभः शुक्रो यद्यच्छुक्रः शुक्रो यत्सप्तमे सप्तमे यच्छुक्रः शुक्रो यत्सप्तमे सप्तमे यद्यत्सप्तमे हन्नहं सप्तमे यद्यत्सप्तमे हन्न सप्तमे हन्नहं सप्तमे सप्तमे हन् शुक्रः शुक्रो हन् सप्तमे हन् शुक्रः शुक्रो हन्नहं शुक्रो गृह्यते शुक्रो हन्नहं शुक्रो गृह्यते शुक्रः शुक्रो गृह्यते स्वे स्वे गृह्यते शुक्रः शुक्रो गृह्यते स्वे स्वे गृह्यते स्व एवैव स्वे गृह्यते स्व एवैव स्वे स्व एवैनमेनमेव स्वे स्व एनमेन आयतन एनमेनमायतने गृह्णाति गृह्णात्यायतन एनमेनमायतने गृह्णाति गृह्णात्यागतन आगतने गृह्णात्यथो गृह्णात्यागतन आगतने गृह्णात्यथो आयतन इत्यायतने गृह्णात्यथो स्वर्गस्वमथो गृह्णात्यथो अथो स्वग्रस्वमथो अथो स्वमेवैव स्वमथो अथो स्वमेव स्वमेवैव स्वग्रस्वमेव छन्दश्छन्द एव स्वग्रस्वमेव छन्दः छन्द एवैव छन्दोन्मनुछन्द एवैव छन्दोन्मनुछन्दश्छन्दो नु पर्यावर्तन्ते नु छन्दश्छन्दो नु पर्यावर्तन्ते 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 वाग् पर्यावर्तन्ते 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 वाग् वै वै वाग् पर्यावर्तन्ते वाग् वै पर्यावर्तन्ते इति परि आवर्तन्ते वाग् वै वै वाग् वा आग्रेणो वै वाग् वा आग्रेणो वै वाग्रेणो भाग्भागाग्रेणो वै वाग्रेणो वाग्रेणो वागष्टमम
वागष्टममष्टमं वागाग्रेण आग्रेणो वागष्टमं वागष्टममष्टमं वाग्वागष्टममहरहरष्टमं वाग्वागष्टममहरहरष्टममष्टममहस्तस्मात् तस्मादहरष्टममष्टममहस्तस्मात् हस्तस्मात् तस्मादहरहस्तस्मादष्टमे ष्टमे तस्मादहरहस्तस्मादष्टमे तस्मादष्टमे तस्मात् तस्मादष्टमे हन्न हन्नष्टमे तस्मात् तस्मादष्टमे हन्न हन्नष्टमे ष्टमे हन्नाग्रहिणो हन्नष्टमे ष्टमे हन्नाग्रहिणः हन्नाग्रेणो हन्न हन्नाग्रेणो गृह्यते गृह्यत आग्रेणो हन्न हन्नाग्रेणो गृह्यते आग्रहिणो गृह्यते गृह्यताग्रहिणो गृह्यते स्वे स्वे गृह्यताग्रहिणो गृह्यते स्वे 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 गृह्यते गृह्यते स्व एवैव स्वे गृह्यते गृह्यते स्व एव स्वे स्व एवैनमेनमेव स्वे स्व एवैनम् एवैनमेनमेवैवैनमायतन आयतन एनमेवैवैनमायतने आयतने गृह्णाति गृह्णात्यायतनमेन भागतने गृह्णाति आयतने गृह्णाति गृह्णात्यायतन आयतने गृह्णाति प्राणः प्राणो गृह्णात्यायतन आयतने गृह्णाति प्राणः गृह्णाति प्राणः प्राणो गृह्णाति गृह्णाति प्राणो वै वै प्राणो गृह्णाति गृह्णाति प्राणो वै प्राणो वै वै प्राणः प्राणो वा ऐन्द्रवाजवो वै प्राणः प्राणो वा ऐन्द्रवाजवः प्राण इति ऐन्द्रवाजवो वै वा ऐन्द्रवाजवः प्राणः प्राण ऐन्द्रवाजवो वै वा ऐन्द्रवाजवः प्राणः ऐन्द्रवायवः प्राणः प्राण ऐन्द्रवायवः प्राणो नवमन्नवमं प्राण ऐन्द्रवायवः प्राणो नवमम् ऐन्द्रवाजव इत्यैन्द्रावाजवः प्राणो नवमन्नवमं प्राणः प्राणो नवममहरहर्नवमं प्राणः प्राणो नवममः नवममहरहर्नवमन्नवममहस्तस्मात् तस्मादहर्नवमन्नवममहस्तस्मात् हस्तस्मात्तस्मादहरहस्तस्मान्नवमे नवमे तस्मादहरहस्तस्मान्नवमे तस्मान्नवमे नवमे तस्मात् तस्मान्नवमे हन्न हन्नवमे तस्मात् तस्मान्नवमे हन्नवमे नवमे हन्नैन्द्रवाजव ऐन्द्रवाजवो हन्नवमे नवमे हन्नैन्द्रवाजवः हन्नैन्द्रवाजव ऐन्द्रवाजवो हन्न हन्नैन्द्रवाजवो गृह्यते गृह्यत ऐन्द्रवाजवो हन्न हन्नैन्द्रवाजवो गृह्यते ऐन्द्रवाजवो गृह्यते गृह्यत ऐन्द्रवाजवो गृह्यते स्वे स्वे गृह्यत ऐन्द्रवाजवो गृह्यते स्वे ऐन्द्रवाजव इत्यैन्द्रवाजवः स्वे स्वे गृह्यते स्व एवैव स्वे गृह्यते स्व एव एवैव स्वे स्व एवैनमेनमेव स्वे स्व एवैनम् एवैनमेवैवैनमागतन आगतनेनमेवैवैनमागतने आयतन आयतन एनमेनमायतने गृह्णाति गृह्णात्यायतन एनमेनमायतने गृह्णाति आगतने गृह्णाति गृह्णात्यागतन आगतने गृह्णात्येतदेतत् गृह्णात्यागतन आगतने गृह्णात्येतत् आयतन इत्यायतने गृह्णाति गृह्णात्येतद्वैव एतत् गृह्णाति गृह्णात्येतद्वै एतद्वैव एतदेतद्वै तृतीयं तृतीयं वा एतदेतद्वै तृतीयं वै तृतीयं तृतीयं वै वै तृतीयं यज्ञं यज्ञं तृतीयं वै वै तृतीयं यज्ञं तृतीयं यज्ञं यज्ञं तृतीयं तृतीयं यज्ञमापदापद्यज्ञं तृतीयं तृतीयं यज्ञमापद यज्ञमापदापद्यज्ञं यज्ञमापद्यद्यदापद्यज्ञं यज्ञमापद्यत् आवद्यद्यदापदापद्यच्छन्दागं श्रीछन्दागं श्रीयदापदापद्यच्छन्दागं छन्दागं सछन्दागं सयद्यच्छन्दागस्याप्नोत्याप्नोति छन्दागं सयद्यच्छन्दागस्याप्नोति छन्दागस्याप्नोत्याप्नोति छन्दागं श्रीछन्दागस्याप्नोति यद्यदाप्नोति छन्दागं श्रीछन्दागस्याप्नोति यत् आप्नोति यद्यदाप्नोत्याप्नोति यदैन्द्रवाजव ऐन्द्रवाजवो यदाप्नोत्याप्नोति यदैन्द्रवाजवः ऐन्द्रवाजव ऐन्द्रवाजवो यद्यदैन्द्र
ऐन्द्रवायवश्वश्व ऐन्द्रवायवो यद्यदैन्द्रवायवश्वः ऐन्द्रवायवश्वश्व ऐन्द्रवायव ऐन्द्रवायवश्व गृह्यते गृह्यते श्व ऐन्द्रवायव ऐन्द्रवायवश्व गृह्यते ऐन्द्रवायव इत्यैन्द्रवायवः गृह्यते गृह्यते श्वश्व गृह्यते यत्र यत्र गृह्यते श्वश्व गृह्यते यत्र यत्र गृह्यते गृह्यते यत्रैवैव यत्र गृह्यते गृह्यते यत्रैव यत्रैव यज्ञं यज्ञमेव यत्र यत्रैव यज्ञम् एव यज्ञं यज्ञमेवैव यज्ञमदृशन्नदृशन् यज्ञमेवैव यज्ञमदृशन् मदृशं यज्ञं यज्ञमदृशं ततस्ततोदृशं यज्ञं यज्ञमदृशं ततः दृशन्नदृशन् तत एवैव ततोदृशन्नदृशन् तत एव ततस्तत एवैनमेनमेव ततस्तत एवैनमेनमेवैवैनं पुनः पुनरेनमेवैवैनं पुनः पुनरेनमेनं पुनः प्रपुनरेनमेनं पुनः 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 प्रयुङ्क्ते युङ्क्ते प्रपुनः पुनः प्रयुङ्क्ते प्रप्रयुङ्क्ते थो अथो युङ्क्ते प्रप्रयुङ्क्ते थो अथो युङ्क्ते युङ्क्ते थो स्वग्स्वमथो युङ्क्ते युङ्क्ते थो स्वमथो स्वगस्वमथो अथो स्वमेवैव स्वमथो अथो स्वमेव स्वमेवैव स्वर्गस्वमेव छन्दश्छन्द एव स्वर्गस्वमेव छन्दः छन्दश्छन्द एवैव छन्दोऽन्वनुछन्द एवैव छन्दो नो छन्दोऽन्वनुछन्दश्छन्दो न पर्यावर्तन्ते पर्यावर्तन्ते छन्दश्छन्दो न पर्यावर्तन्ते पर्यावर्तन्ते पर्यावर्तन्तेऽन्वनु पर्यावर्तन्ते पथः पथः पर्यावर्तन्तेऽन्वनु पर्यावर्तन्ते पथः पर्यावर्तन्ते पथः पथः पर्यावर्तन्ते पर्यावर्तन्ते पथो वै वै पथः पर्यावर्तन्ते पर्यावर्तन्ते पथो वै पर्यावर्तन्त इति परि आवर्तन्ते पथो वै वै पथः पथो वा एत एते वै पथः पथो वा एते एते वै वा एते ध्यध्येते वै वा एते धी एतेऽध्यप्येत एतेऽध्यपथेनापथेनाध्येत एतेऽध्यपथेनापथेनाध्यध्यपथेन यन्ति यन्त्यपथेनाध्यध्यपथेन यन्ति अपथेन यन्ति यन्त्यपथेनापथेन यन्ति ये ये यन्त्यपथेनापथेन यन्ति ये यन्ति यन्ति ये येनान्येन ये यन्ति यन्ति ये येनान्येन ये येन्द्रवाजवादैन्द्रवाजवादन्येन ये ऐन्द्रवाजवादैन्द्रवाजवादन्येनान्येनैन्द्रवाजवात् प्रतिपद्यन्ते प्रतिपद्यन्त ऐन्द्रवाजवादन्येनान्येनैन्द्रवाजवात् प्रतिपद्यन्ते ऐन्द्रवाजवात् प्रतिपद्यन्ते प्रतिपद्यन्त ऐन्द्रवाजवादैन्द्रवाजवात् प्रतिपद्यन्ते तोऽन्तः प्रतिपद्यन्त ऐन्द्रवाजवादैन्द्रवाजवात् प्रतिपद्यन्ते अन्तः ऐन्द्रवाजवादित्यैन्द्रवाजवात् प्रतिपद्यन्ते प्रतिपद्यन्ते अन्तः खलु खल्वन्तः प्रतिपद्यन्ते प्रतिपद्यन्ते अन्तः खलु प्रतिपद्यन्त इति प्रतिपद्यन्ते खल्वन्तः खलु वै वै खल्वन्तः खलु वै वै खलु खलु वा एष वै खलु खलु वा एषः एष वै वा एष यज्ञस्य यज्ञस्यैष वै वा एष यज्ञस्य यज्ञस्यैष एष यज्ञस्य यद्यज्ञस्यैष एष यज्ञस्य यद् यज्ञस्य यज्ञस्य दशमं यज्ञस्य यज्ञस्य दशमं यद्दशममः हरहर्दशमं यद्दशममः दशमं दशमे दशमं दशममहर्दशमे दशमे हरहर्दशमे हन्नहन्दशमे हरहर्दशमे हन्नु दशमे हन्नैन्द्रवाजव ऐन्द्रवाजवो हन्दशमे दशमे हन्नैन्द्रवाजवः ऐन्द्रवाजवो हन्नैन्द्रवाजवो गृह्यते गृह्यत ऐन्द्रवाजवो हन्नैन्द्रवाजवो गृह्यते ऐन्द्रवाजवो गृह्यते गृह्यत ऐन्द्रवाजव ऐन्द्रवाजवो गृह्यते यज्ञस्य गृह्यत ऐन्द्रवाजव ऐन्द्रवाजवो गृह्यते यज्ञस्य ऐन्द्रवाजव इत्यैन्द्रवाजवः यज्ञस्य गृह्यते यज्ञस्यैवैव यज्ञस्य गृह्यते यज्ञस्यैवैव यज्ञस्यैवान्तमन्तमेव यज्ञस्यैवान्तम् एवान्तमेवैवान्तं गत्वा गत्वान्तमेवैवान्तं गत्वा गत्वान्तमन्तं गत्वा पथात् गत्वान्तमन्तं गत्वा पथात् गत्वा पथात्
पन्थां पन्थामपथात् गत्वा गत्वा पथात् पन्थात् पन्थां पन्थामपथादपथात् पन्थामप्यपि पन्थामपथादपथात् पन्थामपि पन्थामप्यपि पन्थामपि यन्ति यन्त्यपि पन्थां पन्थामपि यन्ति यन्त्यप्यपि यन्त्यथो अथो यन्त्यप्यपि यन्त्यथो यन्त्यथो यन्ति यन्त्यथो यथा यथाथो यन्ति यन्त्यथो यथा अथो यथा यथाथो अथो यथा वही यथा वही यथा यथाथो अथो यथा वही यथा यथा वही यथा वही यथा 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 वही यथा प्रतिसारं प्रतिसारं वही यथा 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 वही यथा प्रतिसारं वही यथा प्रतिसारं प्रतिसारं वही यथा प्रतिसारं वहन्ति वहन्ति प्रतिसारं वही यथा प्रतिसारं वहन्ति प्रतिसारं वहन्ति वहन्ति प्रतिसारं प्रतिसारं वहन्ति तादृक् तादृक् वहन्ति प्रतिसारं प्रतिसारं वहन्ति तादृक् प्रतिसारमिति प्रतिसारं वहन्ति तादृक् तादृक् वहन्ति वहन्ति तादृगेवैव तादृक् वहन्ति वहन्ति तादृगेव तादृगेवैव तादृक् तादृगेव तत्तदेव तादृक् तादृगेव तदेव तत्तदेवैव तच्छन्दागुंसि छन्दागुंसि तदेवैव तच्छन्दागुंसि छन्दागुंसि छन्दागुंसि तत्तच्छन्दागुस्यन्योन्यश्छन्दागुंसि तत्तच्छन्दागुस्यन्यः छन्दागुंसि छन्दागुस्यन्योन्यस्यान्यस्यान्यश्छन्दागुंसि छन्दागुस्यन्योन्यस्यान्यस्यान्योन्यस्य लोकं लोकमन्यस्यान्योन्यस्य लोकम् अन्यस्य लोकं लोकमन्यस्यान्यस्य लोकमभ्यभिलोकमन्यस्यान्यस्य लोकमभि लोकमभ्यभिलोकं लोकमभ्यध्यायन्नध्यायन्नभिलोकं लोकमभ्यध्यायन्नध्यायन्नध्यायन्नभ्या अभ्यध्यायन्तानि तान्यध्यायन्नभ्या अभ्यध्यायन्तानि ध्यायन्तानि तान्यध्यायन्नध्यायन्तान्येतेनैतेन तान्यध्यायन्नध्यायन्तान्येतेन तान्येतेनैतेन तानि तान्येतेनैवैवैतेन तानि तान्येतेनैव एतेनैवैवैतेनैतेनैव देवा देवा एवैतेनैतेनैव देवा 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 एवैव देवाभिः देवा एवैव देवाभि देवाभिः देवा देवाभ्यवाहयन्नवाहयनुवि देवा देवाभ्यवाहयन्नवाहयन्नैन्द्रवायवस्यावाहयन्नवाहयन्नैन्द्रवायवस्य वैवा ऐन्द्रवायवस्यावाहयन्नवाहयन्नैन्द्रवायवस्य वै ऐन्द्रवायवस्य वैवा ऐन्द्रवायवस्यैन्द्रवायवस्य वा एतदेतद्वा ऐन्द्रवायवस्यैन्द्रवायवस्य वा एतद् एतदेतद्वैव एतदायतनमायतनमेतद्वैव एतदायतनम् आयतनय्यदायतनमायतनैयच्चतुर्थं चतुर्थं यदायतनमायतनैयच्चतुर्थं यच्चतुर्थं चतुर्थं यच्चतुर्थमहरश्चतुर्थं यच्चतुर्थमः हस्तस्मिन्नहरहस्तस्मिन्नाग्रेण आग्रेणस्तस्मिन्नाग्रेणस्तस्मिन्नाग्रेणो गृह्यते गृह्यताग्रेणस्तस्मिन्नस्तस्मिन्नाग्रेणो गृह्यते आग्रेणो गृह्यते गृह्यत आग्रेणो गृह्यते तस्मात् तस्मात् गृह्यत आग्रेणो गृह्यते तस्मात् गृह्यते तस्मादाग्रेणस्य तस्मात् गृह्यते तस्मादाग्रेणस्य तस्मादाग्रेणस्यायतन आयतन आग्रेणस्य तस्मादाग्रेणस्यायतने आग्रेणस्यायतनाग्रेणस्याग्रेणस्यायतनेन भवेन भव आयतनाग्रेणस्याग्रेणस्यायतनेन भवे आयतनेन भवेन भव आयतन आयतनेन भवे हन्न हन्न भव आयतन आयतनेन भवे हन्न आयतन इत्यायतने हन्न हन्न भवे
नवमे हन्न इन्द्रवायव ऐन्द्रवायवो हन्नवमे नवमे हन्न इन्द्रवायवः इन्द्रवायव इन्द्रवायवो हन्न हन्न इन्द्रवायवो गृह्यते गृह्यत इन्द्रवायवो हन्न हन्न इन्द्रवायवो गृह्यते इन्द्रवायवो गृह्यते गृह्यत ऐन्द्रवायव ऐन्द्रवायवो गृह्यते शुक्रस्य शुक्रस्य गृह्यत ऐन्द्रवायव ऐन्द्रवायवो गृह्यते शुक्रस्य इन्द्रवायव इत्यैन्द्रवायवः शुक्रस्य शुक्रस्य गृह्यते गृह्यते शुक्रस्य वै वै शुक्रस्य गृह्यते गृह्यते शुक्रस्य वै वै शुक्रस्य शुक्रस्य वा एतदेतद्वै शुक्रस्य शुक्रस्य वा एतदेतद्वै वा एतदायतनमायतनमेतद्वै वा एतदायतनम् एतदायतनमेतदेतदायतनं यद्यदायतनमेतदेतदायतनं यत् आयतनं यद्यदायतनमायतनं यत् पञ्चमं पञ्चमं यदायतनमायतनं यत् पञ्चमम् आयतनमित्यायतनं यत् पञ्चमं पञ्चमं यद्यत् पञ्चममहरः पञ्चमं यद्यत् पञ्चममः पंचममहरः पंचमं पंचममहस्तस्मिन्नः पंचमं पंचममहस्तस्मिन्नहरहस्तस्मिन्न इन्द्रवायव ऐन्द्रवायवस्तस्मिन्नहरहस्तस्मिन्न इन्द्रवायवः इन्द्रवायव इन्द्रवायवस्तस्मिन्नस्तस्मिन्न इन्द्रवायवो गृह्यते गृह्यत इन्द्रवायवस्तस्मिन्नस्तस्मिन्न इन्द्रवायवो गृह्यते इन्द्रवायवो गृह्यते गृह्यत इन्द्रवायव ऐन्द्रवायवो गृह्यते तस्मात् गृह्यत इन्द्रवायव ऐन्द्रवायवो गृह्यते तस्मात् इन्द्रवायव इत्यैन्द्रवायवः तस्मात् गृह्यते गृह्यते तस्मादैन्द्रवायवस्यैन्द्रवायवस्य तस्मात् गृह्यते गृह्यते तस्मादैन्द्रवायवस्य इन्द्रवायवस्यैन्द्रवायवस्य तस्मात् तस्मादैन्द्रवायवस्यायतनमायतनैन्द्रवायवस्य तस्मात् तस्मादैन्द्रवायवस्यायतने इन्द्रवायवस्यायतन आयतन ऐन्द्रवायवस्यैन्द्रवायवस्यायतने सप्तमे सप्तम आयतन ऐन्द्रवायवस्यैन्द्रवायवस्यायतने सप्तमे इन्द्रवायवस्येत्यैन्द्रवायवस्यायतने सप्तमे सप्तम आयतन आयतने सप्तमे हन्नहन् सप्तम आयतन आयतने सप्तमे हन्न आयतनमित्यायतने सप्तमे हन्नहन् सप्तमे सप्तमे हन् शुक्रः शुक्रो हन् सप्तमे हन् शुक्रः शुक्रो हन्नहन् शुक्रो गृह्यते गृह्यते शुक्रो हन्नहन् शुक्रो गृह्यते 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 शुक्रः शुक्रो गृह्यत आग्रहणस्य गृह्यते शुक्रः शुक्रो गृह्यत आग्रहणस्य गृह्यते गृह्यत आग्रहणस्य वै वा आग्रहणस्य गृह्यते गृह्यत आग्रहणस्य वै वा आग्रहणस्य वा एतदेतद्वा आग्रहणस्य वा एतदेतद्वै वा एतदायतनमायतनमेतद्वै वा एतदायतनमायतनमेतदेतदायतनं यद्यदायतनमेतदेतदायतनं यत् आयतनं यद्यदायतनमायतनं यत् षष्ठको षष्ठं यदायतनमायतनं यत् षष्ठम् आयतनमित्यायतनं षष्ठको षष्ठं यद्यत् षष्ठमहरः षष्ठं यद्यत् षष्ठमः षष्ठमहरः षष्ठकं षष्ठमहस्तस्मिन्नः षष्ठकं षष्ठमहस्तस्मिन्नहरहस्तस्मिन् शुक्रः शुक्रस्तस्मिन्नहरहस्तस्मिन् शुक्रः शुक्रः शुक्रस्तस्मिन् शुक्रो गृह्यते गृह्यते शुक्रस्तस्मिन् शुक्रो गृह्यते गृह्यते शुक्रः शुक्रो गृह्यते तस्मात् गृह्यते शुक्रः शुक्रो गृह्यते तस्मात् गृह्यते तस्मात् शुक्रस्य तस्मात् गृह्यते तस्मात् शुक्रस्य तस्मात् शुक्रस्यायतने शुक्रस्य तस्मात् शुक्रस्यायतने आयतने शुक्रस्यायतनेष्टम आयतने शुक्रस्यायतनेष्टमे आयतनेष्टम आयतनेष्टमे हन्न हन्नष्टम आयतनेष्टमे हन्न आयतन इत्यायतने हन्नष्टमे हन्नाग्रहिणो हन्नष्टमे हन्नाग्रहिणः हन्नाग्रहिणो हन्नाग्रहिणो गृह्यते आग्रहिणो हन्नाग्रहिणो गृह्यते गृह्यते आग्रहिणो गृह्यते
गृह्यते छन्दागुंसि छन्दागुंसि गृह्यत आग्रहणो गृह्यते छन्दागुंसि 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 गृह्यते छन्दागस्यैव छन्दागुंसि गृह्यते छन्दागस्यैव छन्दागुंसि छन्दागस्यैव तत्तदेव छन्दागुंसि छन्दागस्यैव तदेव तत्तदेवैव तद्विवितदेवैव तद्विवाहयति वाहयति वितत्तद्विवाहयति विवाहयति विविवाहयति प्रप्रवाहयति विविवाहयति प्रप्रवाहयति वाहयति प्रवस्य सोवस्य सः प्रवाहयति वाहयति प्रवस्य सः सोवस्य सः प्रप्रवस्य सो विवाहं विवाहं वस्य सः प्रप्रवस्य सो विवाहं विवाहं वस्य सोवस्य सो विवाहमाप्नोत्याप्नोति विवाहं वस्य सोवस्य सो विवाहमाप्नोति विवाहमाप्नोति विवाहं विवाहमाप्नोति यो य आप्नोति विवाहं विवाहमाप्नोति यः आप्नोति यो य आप्नोत्याप्नोति य एवमेव य आप्नोत्याप्नोति य एवं एवं वेद वेदैवय्याय एवं वेद वेदैवमेवं वेदाथो वेदैवमेवं वेदाथो वेदाथो देवताभ्यो देवताभ्यो थो वेद वेदाथो देवताभ्यः देवताभ्यो देवताभ्यो थो अथो देवताभ्य एवैव देवताभ्यो थो अथो देवताभ्य एव देवताभ्य एवैव देवताभ्यो देवताभ्य एव यज्ञे यज्ञ एव देवताभ्यो देवताभ्य एव यज्ञे यज्ञ एवैव यज्ञे संविदगो संविदं यज्ञ एवैव यज्ञे संविदं संविदं यज्ञे यज्ञे संविदं दधाति दधाति संविदं यज्ञे यज्ञे संविदं दधाति दधाति संविदगो संविदं दधाति तस्मात् तस्मात् दधाति संविदगो संविदं दधाति तस्मात् संविदमिति संविदं दधाति तस्मात् तस्मात् दधाति दधाति तस्मादिदमिदं तस्मात् दधाति दधाति तस्मादिदं तस्मादिदमिदं तस्मात् तस्मादिदमन्योन्य इदं तस्मात् तस्मादिदमन्यः इदमिदमन्योन्यस्मा अन्यस्मा अन्य इदमिदमन्योन्यस्मै अन्योन्यस्मा अन्यस्मा अन्योन्योन्यस्मै ददाति ददात्यन्यस्मा अन्योन्योन्यस्मै ददाति अन्यस्मै ददाति ददात्यन्यस्मा अन्यस्मै ददाति ददाति